नमस्कारः। अद्य भारत सर्वकारस्य मानवसंसाधनविकासमन्त्रालयेन प्रायोजितायां ई पाठशालायां भवतां समेषां छात्राणां मित्राणां च हृदयेन स्वागतं व्याहरामि। अयि भो मित्राणि छात्राश्च, अद्य यः खलु विषयः वर्तते सः वर्तते ज्योतिषगणितम्। एवञ्च यत् खलु पत्रं निर्धारितं वर्तते तद्वर्तते तृतीयं पत्रं सिद्धान्तशिरोमणिः त्रिप्रश्नाधिकारान्तः। एवञ्च यः खलु पाठः वर्तते पञ्चविंशः पाठः नत्कर्मानयनं सूक्ष्मनक्षत्रानयनं च। वस्तुतः सिद्धान्तशिरोमणौ बहवः अधिकाराः सन्ति। तत्तद् अधिकारेषु बहवः विषयाः सन्ति येषां वर्णनम् आचार्यभास्करेण स्वकीयग्रन्थे सिद्धान्तशिरोमणौ सम्यक्तया कृतम् अस्ति। मध्यमाधिकारे मध्यमग्रहाणाम् आनयनं तेषाम् अस्फुटीकरणं च प्रतिपादितं वर्तते। एवञ्च मध्यमग्रहाणाम् अस्फुटीकरणं कथं भवेत् इत्यस्य कृते सिद्धान्तशिरोमणौ अस्पष्टाधिकारस्य रचना कृता। अस्पष्टाधिकारे मन्दफलशीघ्रफलद्वारा ग्रहाणाम् अस्फुटीकरणं तत्र प्रतिपादितं वर्तते। अनेनैव प्रकारेण त्रिप्रश्नाधिकारे बहवः विषयाः सन्ति येषां विवेचनं तत्र त्रिप्रश्नाधिकारे वर्तते। अतः प्रस्तुत वा प्रकृतपाठेऽस्मिन् अत्र त्रिप्रश्नाधिकारान्तः एव अस्माभिः अध्ययनं भविष्यति। तदनन्तरं पाठस्यास्य अध्ययनात् पूर्वं कानिचित् उद्देश्यानि सन्ति वा उद्देश्यं विहाय कोऽपि मन्दोऽपि मूढोऽपि जनः कस्मिन्नपि कार्ये उद्यतो न भवति। तर्हि वयं सुबुद्धाः गणकाः कथम् अस्मिन् अध्याये वा कस्मिन्नपि कार्ये उद्देश्यं विहाय उद्यतो भविष्यामः। अतः पाठस्यास्य अध्ययनात् पूर्वम् उद्देश्यानां चर्चा सम्यक्तया सरलतया वा सूक्ष्मतया अत्र मया क्रियते। वस्तुतः यत् खलु प्रथमम् उद्देश्यं वर्तते तद्वर्तते यत् यः खलु पाठं पठिष्यति स तु नत्कर्मानयने तस्य स्वरूपप्रतिपादने च दक्षः भविष्यति। अर्थात् नत्कर्मस्य स्वरूपं कीदृशं भवति, अस्यानयनं केन प्रकारेण क्रियते, गणितीय अस्य सूत्रं कीदृशं वर्तते इत्यादिकानां समेषां प्रश्नानां ग्रन्थिभेदने च दक्षः भविष्यति। तदनन्तरम् अस्फुटतिथ्यन्तकालसाधने तथा च मध्यग्रहणसाधने प्रवीणः भविष्यति। यथा वयं जानीमः यत् ग्रहणस्य मध्यकालः वस्तुतः तिथ्यन्ते भवति, अतः यः खलु तिथ्यन्तसाधने दक्षः भविष्यति स एव जनः मध्यग्रहणसाधने प्रवीणः भविष्यति। तदनन्तरं यत् खलु अपरम् उद्देश्यं वर्तते तद्वर्तते नक्षत्रानयने ये ये घटकाः मुख्याः सन्ति तेषां स्वरूपप्रतिपादनपुरस्सरं साधनेऽपि चतुरः भविष्यति। वस्तुतः नक्षत्रानयनम् अस्माभिः क्रियते केन प्रकारेण क्रियते इत्यस्य जिज्ञासा मया अत्र प्रथमं तावत् क्रियते। वस्तुतः सर्वे ग्रहाः स्वस्वकक्षावृत्ते भ्रमन्ति, अतः तदनुरोधेन नक्षत्रानयनम् अस्माभिः क्रियते इत्यस्यापि चर्चा अग्रे अग्रिमे पङ्क्तौ भविष्यति वा पाठेऽस्मिन् अग्रे भविष्यति एव। तदनन्तरं सूक्ष्मनक्षत्रसाधनपूर्वकं तस्य मर्मभेदनेऽपि कुशलः भविष्यति। वस्तुतः आचार्यभास्करेण सम्यक्तया कथितं यत् अस्माभिः सूक्ष्मनक्षत्रानयनार्थे तेन उक्तं यत् स्थूलं कृतं भानयनं यदेतद् ज्योतिर्विदां संव्यवहारहेतुः। अर्थात् यत् खलु नक्षत्रानयनम् अस्माभिः कृतं पूर्वमेव तत्तु स्थूलं वर्तते, अतः पाठेऽस्मिन् सूक्ष्मनक्षत्रानयनं कथं भवेत् इत्यस्यापि चर्चा अग्रे भविष्यति। तदनन्तरं खगोलीयभूगोलीयविषयाणां रहस्योद्घाटने समर्थः भविष्यति। अर्थात् नक्षत्राणां कीदृशं प्रभावं भूमौ आपतति इत्यस्यापि चर्चा अस्माभिः क्रियते च। पाठस्यास्य अध्ययने यथा वयं जानीमः यत् अप्रत्यक्षाणि शास्त्राणि विवादस्तेषु केवलं प्रत्यक्षं ज्योतिषं शास्त्रं चन्द्रार्कौ यत्र साक्षिणौ। अर्थात् ज्योतिषशास्त्रस्य प्रत्यक्षं वा प्रत्यक्षत्वं स्वयमेव सिद्धं वर्तते। अत्र सूर्यचन्द्रौ साक्षित्वेन वर्तेते, अर्थात्
एक अर्थात साक्षी रूपेण साक्षित साक्षित्वेन तत्र सूर्य चंद्रयोः अत्र उपस्थिति वर्तते च येषां दर्शनं प्रतिदिनं भवति परञ्च यदा कदा गणितागत ग्रहाः आकाशे प्रमाणीभूताः न भवन्ति अर्थात तेषां दर्शनं नैव संजायते कथं गणितकालात् किञ्चित् पूर्वं सग्रहः आकाशे दृग्गोचर ते ग्रहाः दृग्गोचराः भवन्ति वा तत्पश्चादेव भवन्ति अतोस्मादेव कारणात् सूर्यग्रहणे चन्द्रग्रहणे उदयास् इत्यादि कर्मणि अन्तरम् आपतति इति कथं वस्तुतः तिष्ठन्ते परमादिशेत् इत्यादिना परमान्ते एव मध्यग्रहणं भवति इति तु विद्वद्वर्यैः उक्तं वर्तते परञ्च ये ग्रहाः अस्माभिः आनीयन्ते ते मध्यमतिष्ठन्तकालिकाः भवन्ति न तु अस्फुटतिष्ठन्तकालिकाः एवञ्च ग्रहणं तु अस्फुटतिष्ठन्ते भवति अतः येन संस्कारेण वा संस्कारविशेषेण मध्यमतिष्ठन्तकालिकाः ग्रहाः अस्फुटतिष्ठन्तकालिकाः भवन्ति तदेव नटकर्म नाम अस्य कारणावसरे वा अस्य किं कारणं वर्तते इत्यस्य चर्चा भास्करेण क्रियते स्वकीयग्रन्थे सिद्धान्तशिरोमणौ वस्तुतः कथयति भास्करः यत् प्राक्पश्चात् प्रतिमण्डलस्थखचरं द्रष्टा कुमध्यस्थितः कक्षायां खलु यत्र पश्यति न तं नो तत्र भूपृष्ठगः मध्याह्ने तु कुमध्यपृष्ठगनरौ तुल्यं यतः पश्यतस्तेनोक्तं नतकर्मलम्बनविधौ या युक्तिरत्रापि सा अस्य अर्थत्वेन कथयति आचार्यः यत् भूमध्यस्थितः द्रष्टा प्रतिमण्डलस्थं ग्रहं पूर्वं वा पश्चिमकपाले यस्मिन् स्थाने पश्यति तस्मिन्नेव स्थाने भूपृष्ठस्थद्रष्टा तं ग्रहं न पश्यति मध्याह्नकाले भूगर्भभूपृष्ठसूत्रयोः ऐक्यात् नताभावं भवति एवं सग्रहः समानमेव स्थाने दृग्गोचरः भवति अतः ग्रहेषु नतकर्म लम्बनवत् भवति लल्लाचार्योप्याह अत्र अस्मिन् सम्बन्धे यत् भूदलं मध्यस्थस्य द्रष्टुर्भूगर्भस्य वा दृष्टिः स्वाभिमुखं याति समं न लम्बनं तेन मध्याह्ने पूर्वापरं कुवृत्ते लम्बनलिप्तोपपत्तिरुक्ताया याम्यो दक्षितिजा क्षितिजवशात् सागेया अवनिलिप्तानाम् अत्र आचार्यवटेश्वरूपी कथयति स्वकीयसिद्धान्ते यत् प्राग्परकपालयोः कुदलकला लम्बनं क्षयमतः स्वं भूदलपृष्ठगनरयोर्दृक्साम्या लम्बनं न मध्याह्ने अत्र उपपत्तिर्या प्रोक्ता प्राग्परे लम्बने अवनतिविरहे लम्बनविरहे अवनतौ याम्योत्तरे सा तथैवास्ति स्वरूपं पश्यन्तु तावत् क्षेत्रेऽस्मिन् यत् अत्र किं स्वरूपं वर्तते क्षेत्रेऽस्मिन् अत्र अस्मिन् क्षेत्रे प्रीवर्तते भू वर्तते अत्र भू इत्युक्ते भूकेन्द्रं वर्तते प्री इत्युक्ते भूपृष्ठद्रष्टा अत्र प्रियस्थाने स्थितोऽस्ति अस्मिन्नेव क्रमे च च यखलु यत्खलु क्षेत्रे अक्षरे स्तः यत् स्वाभिमण्डले चन्द्रः ख इत्युक्ते खमध्या सु सु स्वरविशेष अत्र स्वाभिमण्डले सूर्यः चन्द्रविमण्डले चन्द्रः अनेनैव प्रकारेण अत्र सूर्यस्य खमध्ये स्थितत्वात् भूगर्भदृक् दृक्सूत्रयोः ऐक्यात् न तस्य अभावः वर्तते परञ्च च स्थाने भूगर्भदृष्टिसूत्रयोः अन्तरात् सु एक कतुल्यम् अन्तरं नतरूपेण प्राप्यते अयं संस्कारोऽपि लम्बनवदेव विद्यते वस्तुतः अत्र मया वारं वारं लम्बनस्य चर्चा क्रियते अत्र लम्बनस्य स्वरूपम् अत्र किञ्चित् मया वक्ष्यते यत् किं नाम लम्बनं यथा वयं जानीमः यत् लम्बते अनेन इति लम्बनम् अर्थात् भूगर्भाभिप्रायिक भूपृष्ठाभिप्रायिकसूत्रयोः पूर्वापरम् अन्तरं लम्बनं भवति वस्तुतः सूर्यः स्ववृत्ते अर्थात् क्रान्तिवृत्ते भ्रमति चन्द्रः स्वविमण्डले भ्रमति अनेनैव प्रकारेण यस् तिष्ठन्ते वा अमान्ते एव अमान्तात् अमान्तं कदा भवति यत् सूर्यचन्द्रयोः एक सूर्यचन्द्रौ एकस्मिन् दृष्टिसूत्रे आगच्छतः अतः
सूर्यचंद्रौ यदा एकस्मिन्नेव दृष्टिसूत्रे कस्मिन्नपि काले आगच्छतः तदा अस्पष्टस्य अस्पष्ट अमान्तः भवति अमान्तं भवति इति सिद्धं वर्तते। परञ्च भूगर्भाभिप्रायिक भूपृष्ठाभिप्रायिक भेदेन यत्र भूगर्भीयसूत्रं लगति तत्र भूपृष्ठीयसूत्रं तस्मिन्नेव स्थाने न लगति, तयोर्मध्ये किञ्चित् अन्तरं भवति। अतः तदेवान्तरम् अत्र लम्बनरूपेण अस्य अस्मिन् ज्योतिषशास्त्रे लम्बननाम्ना व्यवहृतो भवति। अतः लम्बनवदेव अस्य चर्चा आचार्यैः कृतमस्ति। अयं संस्कारोऽपि लम्बनवदेव विद्यते, अत्र नास्ति किञ्चित् विशेषः। तदनन्तरं सूक्ष्मनक्षत्रानयने पाठस्यास्य यत् खलु शीर्षकः वर्तते तस्मिन् सम्बन्धे अस्माभिः विचार्यते। सूक्ष्मनक्षत्रानयनम् अत्र मया समुपस्थाप्यते। यथा वयं जानीमः यत् आकाशे ये गतिमन्तः पिण्डाः ते बृहपदवाचकाः, तथा च येषु पिण्डेषु गत्याभावो वर्तेते ते नक्षत्रपदवाचकाः। यथा परिभाषया एव स्वरूपम् अस्पष्टं समायाति यत् नक्षरतीति नक्षत्रम्, अर्थात् येषु पिण्डेषु स्वगतित्वं नास्ति ते ज्योतिषशास्त्रे नक्षत्रनाम्ना अभिहितो भवन्ति एव। तत्र अनन्ते नभोमण्डले अनन्तनक्षत्राणि सन्ति, ये रात्रौ दृग्गोचराः भवन्ति, परन्तु प्रयोजनाभावात् समेषां नक्षत्राणां गणना अस्माभिः न क्रियते। क्रान्तिमण्डले यानि मुख्यनक्षत्राणि सन्ति सप्तविंशतिसङ्ख्यकाः, तेषामेव गणना प्रभावदृष्ट्या ज्योतिषशास्त्रे भवति। तेषां नामानि क्रमशः सन्ति यथा अश्वनी भरणी चैव कृत्तिका रोहिणी तथा मृगशीर्षस्तथा आद्रा पुनर्वसुरतः परं पुष्यश्लेषा मघा प्रोक्ता पूर्वाचोत्तर फाल्गुनी हस्तश्चित्रा तथा स्वाति विशाखा तदनन्तरम् अनुराधा तथा ज्येष्ठा मूलभं च ततः परम्। इत्यनेन प्रकारेण सप्तविंशतिसङ्ख्यानां सदशतफलहेतवे, अर्थात् एतान्येव नक्षत्राणि वस्तुतः फलप्रतिपादिकानि सन्ति। नक्षत्राणां माध्यमेनैव फलस्योपपत्तिर्भवति। सर्वे ग्रहाः स्वस्वकक्षामण्डले भ्रमन्ति एव इति तु पूर्वमेव मया उक्तम्। स्वस्वविमण्डले गच्छन् सन् ते तु सप्तविंशतिनक्षत्राणां क्रमणं कुर्वन्ति एव, तथा च द्वादशराशीणामेव अपि क्रमणं कुर्वन्ति। अतः येषु येषु नक्षत्रेषु तेषां सञ्चरणं भवति वा येषु येषु नक्षत्रेषु तेषां गमनं भवति, अतः नक्षत्रराशानुरोधेन ग्रहाणां प्रभावः भूमौ आपतति। यदा शुभस्थाने सग्रहः गच्छति तस्य व्यवहारः फलितशास्त्रे शुभनाम्ना भवति, यदा अशुभस्थाने वा नीचरासौ गच्छति तदा फलितशास्त्रे शास्त्रे तस्यापि प्रभावः सम्यक्तया वर्णितोऽस्ति। अतः फलप्रभाव उत्पादकशास्त्रमिदमपि वर्तते ज्योतिषशास्त्रम्। अनेन ज्ञायते यत् राशादि परिमाणपरिचायकस्य क्रान्तिवृत्तस्य यः सप्तविंशतितमो विभागः स नक्षत्रपदवाचकः, अर्थात् यथा वयं जानीमः यत् एकविंशतिसहस्र षट्शत कलात्मकं यत्तु वृत्तं भवति तस्य चेत् सप्तविंशतितमो विभागः क्रियते, तदा त्रयोदश अंशः विंशतिकलात्मकं मानं समायाति। अर्थात् एकनक्षत्रस्य मानं त्रयोदश अंशः विंशतिकला भवति इति तु अस्पष्टमेव वर्तते। अस्य साधनं कथं भवति इति तु सम्यक्तया सर्वे जानन्ति एव। अस्मिन्नेव सम्बन्धे वस्तुतः भास्करेणापि एवं च गणेशदैवेद्येनापि अस्य चर्चा सम्यक्तया कृतमस्ति। कथयति यत् रविरसै वीरबिन्दुलवाहृता फलमितस्तिथयः कर्णानि च पुरहितानि च तानि बवादितः सकुनितोषितभूतदलादनु ग्रहकला सरबिन्दुकलाहृताः खखगजैश्च भयोगमितिक्रमात् अथ हृताः स्वगतैश्च विलिप्तिकाः स्वगतिभिश्च गता गतनाडिकाः। इत्यनेन प्रकारेण नक्षत्रादीनाम् आनयनस्य चर्चा आचार्यैः कृतमस्ति। परञ्च इदं नक्षत्रानयनं तु भास्करमते स्थूलं वर्तते, इतोपि सूक्ष्मनक्षत्रस्य विशदवर्णनं पाठे भविष्यति एव। वस्तुतः पाठस्यास्य अध्ययनात् पूर्वं कानिचित् पदानि सन्ति येषां ज्ञानम् अस्माभिः अवश्यमेव कर्तव्यम्।
यत् खलु प्रथमं पदं वर्तते नतांसा तस्यापि चर्चा मया अत्र क्रियते अयम् अग्रे आगम इदं पदम् अग्रे आगमिष्यति वस्तुतः दृग्वृत्ते खमध्यात् ग्रहावधि नतांसाः भवन्ति एवञ्च नवत्यंसाच्चेत् नसांसाः विशोध्यते तदा उन्नतांसाः भवन्ति एव तदनन्तरं वर्तते दृग्वृत्तं दृग्वृत्तस्य निर्माणं केन प्रकारेण भवति यत् खमध्यग्रहयोर्गतं वृत्तं दृग्वृत्तं भवति तदनन्तरम् एकं पदं वर्तते पञ्चाङ्गं ज्योतिषशास्त्रे पञ्चानाम् अङ्गानां चर्चा सम्यक्तया अस्माभिः प्राप्यते तानि च सन्ति तिथि योग करणं नक्षत्रम् एवं वारश्च एतेषाम् एव व्यवहारः सम्यक्तया वा सामान्यतया पञ्चाङ्गपदेन भवति इति पश्यन्तु तावत् वृत्तचित्रेऽस्मिन् प्रथमं तावत् मध्यग्रहणं वर्तते मध्यग्रहणं कदा भवति तदा तिथ्यन्ते भवति इति तु सामान्यमतं वर्तते तिथ्यन्तसाधनार्थं वस्तुतः सूर्यचन्द्रौ अस्फुटसूर्यचन्द्रौ आवश्यकौ वर्तेते एवञ्च सूर्यचन्द्रे वस्तुतः नत्कर्मस्य चर्चा आचार्यैः कृतमस्ति तदनन्तरम् अस्य पाठस्य कृते वस्तुतः नत्कर्मस्य साधनं केन प्रकारेण भवेत् इत्यस्य कृते आचार्यभास्करः एकं सूत्रं वदति यत् तिथ्यन्तनाडी नतबाहुमौर्व्या लव्यार्कसीतान् सुफले विनिघ्ने क्रमेण भक्ते नखगोसमुद्रै पङ्गाग्निवेदै फलहीनयुक्तः प्राक्पश्चिमस्थस्तरणिर्विधुः प्राक् ऋणे फले युक्त इतोन्यथोनः मुहुस्फुटातो गृहणेरविन्दुः तिथिस्थितं जिष्णुसुतो जगाद अत्र एकं पदं वर्तते यत् जिष्णुसुतो जगाद अर्थात् इदमेव स्वरूपं वस्तुतः ब्रह्मगुप्तेनापि स्वकीयग्रन्थे कथितमस्ति पश्यन्तु तावत् अस्य सरलार्थः केन प्रकारेण भवति वा सरलार्थस्य स्वरूपं कीदृशं वर्तते चन्द्रग्रहणे वा सूर्यग्रहणे तिष्ठन्ते याः नतनाडिकाः ताः रसे गुणिते सति नतांसाः भवन्ति तेषां लघुज्या प्रकारेण भुजज्या साध्या ताः स्थानद्वये स्थाप्य पुनः उभौ क्रमशः सीतांशु भुजफले गुण्ये अर्कस्य नखगोसमुद्रैः चन्द्रस्य कोङ्गाग्निवेदैर्भाज्ये यदि फले अंशाद्ये गुणिते तर्हि अंशाद्या लब्धिर्ग्राह्या यदि कलाद्ये तर्हि कलाद्या इति तु स्पष्टं वर्तते तेन लब्धफलेन प्राक्कपालस्थो रविर्हीनः कार्यः यदि पश्चिमः तदा युक्तः कार्य इति तु स्पष्टं वर्तते इदमपि सरलतया अस्माभिः ज्ञातव्यमस्ति विधुस्तु प्राक्कपालस्थे ग्रहणे च फले वर्तमाने युक्तः कार्य अतोऽन्यथा प्राक्पश्चाद्वा हीन एव अतः पुनस्तिथि नत्कर्म च यावदविशेषः इति तु जिष्णुसुतः अर्थात् ब्रह्मगुप्तः कथयति इति भास्करेण प्रथमं तावत् एव उद्घोषितम् अत्र का उपपत्तिः वर्तते नतकर्मस्य पश्यन्तु अत्र त्रिलवोनशक्रभागा रवे दिनकलोन रदा हिमांसो इति विधानेन चन्द्रार्कयोर्मन्दनिच्योच्चपरिधयः पठिताः आचार्यभास्करेण तेभ्यो यथोक्त्या तयोः फले समानीय अस्फुटौ रविचन्द्रौ कार्यौ रविचन्द्रौ कथम् अस्फुटौ भवता तथा तेषां संस्काराणां चर्चा अस्पष्टाधिकारे वर्णितमस्ति तत्र मयापि उक्तं यत् कीदृशं वर्तते मन्दफलयोः मन्दफलशीघ्रफलयोः स्वरूपं पूर्वे पाठे अतः ताभ्यां स्फुटचन्द्रार्काभ्यां तिथ्यन्तं विधाय तयोर्ग्रहणं संसाधितं तच्च ग्रहणं दिक्प्रत्ययकारको न भवति अतो वास्तवग्रहणसाधनार्थं ब्रह्मगुप्तेन नत्कर्म विहितम् अर्थात् अस्य किं प्रयोजनं वर्तते अत्रैव अस्फुटो भवति यत् अस्फुटग्रहणसाधनार्थम् अर्थात् अस्फुटतिथ्यन्तकालसाधनार्थं नतस्य आवश्यकता ज्योतिषशास्त्रे वा सिद्धान्तस्कन्धे विहितमस्ति पूर्वं ये मन्दनीचोच्चपरिधयः पठिताः ते मध्याह्नकालिक एव सूर्यस्य प्रागुन्मण्डले विंशतिकलाधिकाः पश्चिमोन्मण्डले च ताभिरूनाः परिधयो भवन्ति इति तु अस्पष्टं वर्तते एवं ऋणे फले धनफले तु प्रागुन्मण्डलस्थे सवितरि ताभिः कलाभिः ऊना
पश्चिमे च अधिकाः इति तु। एवं चंद्रस्य रेडेफले प्रागुन्मण्डलस्थे द्विपञ्चाशत् कलाभिः ऊना, पश्चात् ताभिः अधिका मध्याह्नपरिधयः कार्यः। धनफले तु प्राक्पश्चाद्वा ताभिः कलाभिः ऊनो मध्यपरिधिः अस्फुटपरिधिः स्यात् इति सर्वे जानन्ति एव। एवं पठितयोर् मध्याह्न अवदैकपरिधयोः अन्तर्वशेन अभीष्टस्थानीयौ तयोः अस्फुटपरिधि विधाय ताभ्याम् इष्टसामयिकौ अस्फुटौ चन्द्रार्कौ ग्रहणोपयोगिनौ कर्तव्यौ। ब्रह्मगुप्तस्य का परिभाषा वर्तते पश्यन्तु तावत्। तद्युदलपरिध्यन्तरगुणा हृता त्रिज्यया च नतजीवा ऊने धनमृणमधिके दिनार्धपरिधौ स्फुटपरिधिः। भास्कराचार्यैरपि एतस्य आनयनम् उपहृत्य शोपनिबद्धौ निवेशितम्। तत्र रवेः परिभ्यन्तरं विंशतिकला अर्थात् एक विभाजित त्रिभागाः भवन्ति, अतोनुपातः क्रियते। यदि त्रिज्यातुल्या नतकालज्या परिभ्यन्तरम् एकबटे तीन भागसमं लभ्यते तदा भीष्टनात् नतकालज्या किमिति जातं किं यत् अभीष्टकालिक परिभ्यन्तरम्। पश्यन्तु तावत् अत्र ज्ञान बटे त्रि पुनः अन्योनुपातः अस्माभिः क्रियते। मध्याह्नपरिधिना यद्येतत् मन्दफलं तदा पूर्वानितेन परिभ्यन्तरेण किं जातं यत् परिभ्यन्तरसम्बन्धिफलम्। अत्र रविमन्दफलबटे परिधि, अनेनैव प्रकारेण ज्ञान बटे त्रिज्या, अनेनैव प्रकारेण अत्र अस्य गणितीयस्वरूपम् आचार्यैः सम्यक्तया प्रतिपादितम्। पश्यन्तु तावत् अत्र अस्य स्वरूपं कीदृशं वर्तते गणितीयस्वरूपदेशेन। एवं चन्द्रस्यापि परिभ्यन्तरम् अत्र वर्तते यत् द्वापञ्चाशत् कला अस्य किं भागं भवति यत् द्विपञ्चाशत् बटे पञ्चदश भागाः अत्रापि वर्णितं वर्तते। अत्राचार्येण ज्ञान त्रयोदश एवञ्च विंशत्यधिक एकशतं दशमलव पञ्चदश एतत् परिभ्यन्तरस्थाने ज्ञान बटे अष्टत्रिंशत् अधिक एकशतं स्वल्पान्तरात् एव इदमेव परिभ्यन्तरं स्वीकृत्य क्वङ्गाङ्गनिवेदसमोहारः पठितः। आभ्यां फलाभ्यां संस्कृतौ चन्द्रार्कौ अस्फुटौ अर्थात् ग्रहणोपयुक्तौ भवेत्। अत्रानुपातविषयश्च सम्यक् गतित्वात् चालने च अस्फुटगत्योः प्रतिक्षणं विलक्षणत्वाच्च नैष संस्कारः सकृत्साधनोपयुक्तः अर्थात् असकृत्कर्म विधाय अस्य संसाधनं कर्तव्यं। तेन अनेन प्रकारेण अस्य उपपत्तिः समायाति। परञ्च अत्र किञ्चित् विशेषः वर्तते। पश्यन्तु तावत् अस्यानयनं सकृत्प्रकारेणापि भवितुमर्हति। यथा उक्तम् आचार्यभास्करेण यत् अस्यानयनं सकृत्प्रकारेण नैव कर्तुं शक्यते, परञ्च अस्यानयनं सकृत्प्रकारेणापि भवितुमर्हति। कथम्? अस्यापि चर्चा अत्र मया क्रियते। यथा मध्याह्नपरिधितः प्रस्फुटीकृताभ्यां रविचन्द्राभ्यां साधितः तिथ्यन्तो गणितागतस्तिथ्यन्तः भवतीति, तथा च अस्कृतसाधितनत्कर्मसंस्कृतश्चन्द्रो चन्द्रार्को उत्पन्नतिथ्यन्तो ग्रहणोपयुक्तौ वास्तविकतिथ्यन्तः कथ्यते। तिथ्यन्तयोः अनयोः तिथ्यन्तयोः अन्तर्घटिकामानं चेत् अत्र या कल्प्यते आभिर्घटिकाभिश्चालितौ रविचन्द्रौ ग्रहणोपयुक्तौ भवतः। अतः अनुपातेन या घटिकासम्बन्धिन्यो रविचन्द्रयोः अन्तर्कला चेत् भवति इति तदा चन्द्रगतेः रविगतिः विशोध्यते, एवं च या इत्यनेन गुण्यते एवं च षष्ठ्या विभाज्यते तदा फलमायाति गो या, अन्यथा वा तदन्तर्कलाः साध्यन्ते। तत्र गणितागततिथ्यन्ते कल्प्यन्ते रवेर्नत्कालभागाः चेत् अत्र न स्वीक्रियते, तदा किं स्वरूपं भवति? वास्तविकगणिततिथ्यन्तयोः अन्तर्घटिकासम्बन्धिनो अंशाः षट् या अस्य कल्पनापि क्रियते। अनयोः संस्कारेण वास्तवतिथ्यन्ते नत्कालभागाः, अनेन न धनऋणं षड् या इति तु। ततो भास्करस्य विधानेन रवेर्वास्तवं चालनफलनं किं भवति, फलं किं भवति, अस्यापि सन्दर्शनम् अस्माभिः
सूत्रात्मक रूपेण सम्यक्तया कर्तुं शक्यते। यत् रवि मंद फल ज्ञा चेत् इदं मानम् न धनऋणम् षड् या इत्यनेन संगुण्य चतु नव द्वि शून्य इत्यनेन विभाजिते तदा रविर्वास्तवं चालनं फलम् आयाति। अनेनैव प्रकार चंद्रस्य वास्तवं नत्कर्म केन प्रकारेण समायाति चंद्रस्य मन्दफलज्ञा एवञ्च इदं मानं चेद् न धनवनं षड् या इत्यनेन गुण्यते तदनन्तरं चतुस्त्रि सप्त पञ्च इत्यनेन विभाजिते तदा फलम् आयाति। आभ्यां नतकर्माभ्यां स्फुटौ वा संस्कृतौ रविचन्द्रौ अस्फुटौ वास्तवतिष्ठन्तकालिकौ भवेताम्। तयोरन्तरं वास्तवगणितागततिष्ठन्तकालान्तरकालिक रविचन्द्रान्तरेण समं भवतीति प्रायशः गणितेन दृष्टमस्ति। नान्यथा तिथ्यन्यत्वव्यपदेशः साधीयात्। अतः पूर्वानीतनत्कर्मणोः संस्कारः प्रागानीतेन या सम्बन्धिगतिमानेन समः स्यात् इति तु गणितेनापि समायाति। पश्यन्तु तावत् गणितमिदम्। तदनन्तरं लघुज्याप्रकारेणापि अस्य संसाधनम् अस्माभिः कर्तुं शक्यते एवञ्च गणितीयस्वरूपम् अस्य अनेनैव प्रकारेण समायाति। तदनन्तरम् अत्र सूक्ष्मनक्षत्रानयने वा सूक्ष्मनक्षत्रानयनसम्बन्धे अस्माभिः किञ्चित् विचार्यते। वस्तुतः नक्षत्रस्य स्वरूपं मया पूर्वमेव प्रतिपादितम् यत् नक्षत्रस्य स्वरूपं केन प्रकारेण भवति। वस्तुतः अत्र पुनः अस्य स्वरूपं मया प्रतिपाद्यते यत् भांसात्मकस्य क्रान्तिवृत्तस्य ये सप्तविंशतिभागाः भवन्ति वा यानि सप्तविंशतिभागाः भवन्ति तान्येव नक्षत्रपदवाचकाः भवन्त्येव। परञ्च भास्करेण स्पष्टाधिकारे अस्य चर्चा कृतमेव वर्तते भास्करेण यत् केन प्रकारेण नक्षत्राणां साधनं भवेत्। परञ्च अत्र अस्य सूक्ष्मतया साधनं कथं भवेत् इत्यस्यापि चर्चा आचार्यभास्करः करोति। कथयति भास्करः यत् स्थूलं कृतं भानयनं यदेतद् ज्योतिर्विदांसं व्यवहारहेतुः सूक्ष्मं प्रवच्छेत मुनिप्रणीतं विवाहयात्रादिफलप्रसिद्ध्यै अध्यर्धभोगानि च षडत्र तज्ञा प्रोचुर्विशाखादितिभद्ध्रुवाणि षडर्धभोगानि च भोगिरुद्र वातान्तकेन्द्राधिपवारुणानि शेषाण्यतः पञ्चदशैकभोगा युक्तो भवोगः ससिमध्यभुक्तिः सर्वरक्षभोगो नितचक्रलिप्ता वैश्वाग्रतः स्याद्दभिद्भोगः कलीकृतादिष्टखकादिशोऽध्यात् दस्रादिभोगान् गतभानि निध्यात् विशुद्धसङ्ख्यानि गतं तु शेष मशुद्धभोगात् पतितं तदिष्टम् गतागते षष्ठिगुणे विभक्ते गृहस्य भुक्ता घटिका तदैस्याः। अस्य अत्र नक्षत्राणां समूहः वर्तते। पश्यन्तु तावत् अत्र पूर्वं यन्नक्षत्राणयनं कृतं तत् स्थूलम् अर्थात् लोकमात्रैकव्यवहारार्थं कृतमस्ति। अत्र विवाहयात्रादौ सम्यक् फलसिद्ध्यर्थं सूक्ष्मनक्षत्रानयनार्थं च गर्गादिमुनिभिः प्रणीतं तत् कथयामि कथयति भास्करः। अर्थात् अत्र आगमप्रमाणं वर्तते। प्रमाणत्वेन आगमस्य चर्चा आचार्यभास्करेण कृतम् अस्ति। अर्थात् अत्र गर्गादिमुनयः ये सन्ति ये मन्त्रद्रष्टारः सन्ति ते एव ऋषयः अत्र प्रमाणत्वेन स्थिताः सन्ति। तत्र षडर्धभोगानि अर्थात् विशाखा पुनर्वसु रोहिणी एवं च उत्तरात्रयनक्षत्राणि सन्ति। षडर्धभोगसंज्ञकानि अश्लेषा आर्द्रा स्वाति भरणी ज्येष्ठा सदभिषकनक्षत्राणि सन्ति। तेभ्यः शेषाणि पञ्चदशैकभोग्यसंज्ञकानि। भोगप्रमाणं तु अस्य मानं कीदृशं वर्तते तत्र शशिमध्यभुक्तिः अर्थात् सप्त नव शून्य एवञ्च त्रिपञ्च कला एवञ्च विकलात्मकेन अस्य स्वरूपं वर्तते। अध्यर्धभोगसंज्ञकानि द्वि एक अष्ट पञ्च पञ्च द्वि अर्धभोगसंज्ञकानि येषां चर्चा अत्र वर्तते अर्थात् त्रि नव पञ्च कला एवं च सप्तदश विकला सर्वर्क्षभोगैरूनितानां चक्रकलानां यच्छेषं सोऽभिजित् अभिजित् नक्षत्रस्य भोगः भवत्येव। ग्रहकलिकृत्य अश्विन्यादीनां भोगान् विशोधयेत्
यावन्तः शुद्धा तावन्ति गतभानि जानीयात् शेषाः कला गतसंज्ञाः ता अशुद्धभोका चेद् विशोध्यते तदा यस्य संज्ञाः ता गतस्याः कला षष्ठिगुणा ग्रहगत्या भक्ता गतस्याः घटका भवन्ति इति अस्य चर्चा वा उपपत्तिः का वर्तते अस्यापि चर्चा मया अत्र क्रियते पूर्वं किल ग्रहकलाः सर्वेन्दुकला हृताः खगजैश्चेत्यादिना यन्नक्षत्रानयनं कृतं तत् स्थूलं भचक्रस्य सप्तविंशति विभागात्मकत्वात् किन्तु न हि तथा तेन नक्षत्राणां निवेशो यतस्तेषु केचन सराग्रेषु तिष्ठन्ति अतस्तेषां योगतारकोपरिगतं कदम्बपर्वतवृत्तं यत्र भचक्रे लग्नं तत्र तत्स्थानम् एवं कृते तेषु अध्यर्धभोगाः षडर्धभोगाः शेषाणां पञ्चदशानाम् अपि अर्धभोगोर्धचन्द्रस्य मध्यगतिसमः अभिजिन्नक्षत्रस्य भोगः एतावदेव भोगप्रमाणी कृत्य आगमस्य चर्चा अत्र उपपत्तिरूपेण आचार्येण कृतमस्ति साधने तु ग्रहकलाभ्यो येषां क्रमेण भोगाः शुध्यन्ति तानि ग्रहरहितानि यन्न शुध्यन्ति तदग्रधिष्ठितमिति तस्य शेषं गतं तत् स्वभोगात् शुद्धम् एष्यं भवतीति अस्पष्टमेव अस्योपपत्तिः चेत् पाठस्यास्य सारांशरूपेण अध्ययनम् अस्माभिः क्रियते तदा मध्यमतिथ्यन्त अस्फुटतिथ्यन्तयोः अन्तरं नाम नत्कर्म ग्रहणे ग्रहेषु नत्कर्म कृत्वा तिथ्यादीनां साधनम् अस्फुटतिथ्यन्तप्राप्तये भवति क्रियते च अस्य स्वरूपं क्षेत्रं च लम्बनवदेव भवति यथा तु मया पूर्वमेव उक्तं भास्करेण ब्रह्मगुप्तोक्त नत्कर्मस्य चर्चा कृतमस्ति अत्रापि सिद्धान्तशिरोमणौ अत्र सुखनक्षत्रानयनं केवलमेव यात्राविवाहादीनां सिद्धिहेतवे एव कृतम् इति तु मुनीनाम् अभिमतं वर्तते सूक्ष्मनक्षत्रानयने का उक्तिः वर्तते वा किं स्वरूपं वर्तते अत्र आगम एव प्रमाणत्वेन वर्तते इत्थं नक्षत्रानयनस्य चर्चा आचार्यभास्करेण कृतम् अनेन प्रकारेण अत्रैव पाठस्यास्य परिपूर्तिर्भवति इत्युक्त्वा प्रणमामि विरमामि जयतु संस्कृतं जयतु भारतम्।